अथ द्वात्रिंशः सर्गः। ब्रह्मयो निर्महानासीत् कुशो नाम महातपाः अक्लिष्टव्रतधर्मज्ञः सज्जनप्रतिपूजकः सोमहात्मा कुलीनायाम् युक्तायाम् सुमहाबलान् वैदर्भ्याम् जनयामास चतुरः सदृशान् सुतान् कुशाम्बम् कुशनाभम् च असूर्तरजसम् वसुम् दीप्तियुक्तान् महोत्साहान् क्षत्रधर्मचिकीर्षया तानुवाच कुशः पुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियताम् पालनम् पुत्रा धर्मम् प्राप्स्यथ पुष्कलम्। कुशस्य वचनम् श्रुत्वा चत्वारो लोकसत्तमाः निवेशम् चक्रिरे सर्वे पुराणाम् नृवरास्तदा। कुशाम्बस्तु महातेजाः कौशाम्बीमकरोत्पुरीम् कुशनाभस्तु धर्मात्मा पुरम् चक्रे महोदयम्। असूर्तरजसो नाम धर्मारण्यम् महामतिः चक्रे पुरवरम् राजा वसुनाम गिरिब्रजम्। एषा वसुमती नाम वसोस्तस्य महात्मनः एते शैलवराः पञ्च प्रकाशन्ते समन्ततः। सुमागधी नदी रम्या मागधान् विश्रुताययौ पञ्चानाम् शैलमुख्यानाम् मध्ये मालेव शोभते। शैषा हि मागधी राम वसोस्तस्य महात्मनः पूर्वाभिचरिता राम सुक्षेत्रा सस्यमालिनी। कुशनाभस्तु राजर्षिः कन्याशतमनुत्तमम् जनयामास धर्मात्मा घृताच्याम् रघुनन्दन। तास्तु यौवनशालिन्यो रूपवत्यः स्वलङ्कृता उद्यानभूमिमागम्य प्रावृषीवशतहृदाः गायन्त्यो नृत्यमानाश्च वादयन्त्यस्तु राघव आमोदम् परमम् जग्मुर्वराभरणभूषिताः। अथ ताश्चारु सर्वाङ्ग्यो रूपेणाप्रतिमा भुवि उद्यानभूमिमागम्य तारा इव घनान्तरे। ताः सर्वा गुणसम्पन्ना रूपयौवनसंयुताः दृष्ट्वा सर्वात्मको वायु हृदम् वचनमब्रवीत्। अहम् वः कामये सर्वा भार्या मम भविष्यथ मानुषस्त्यज्यताम् भावो दीर्घमायुरवाप्स्यथ। चलम् हि यौवनम् नित्यम् मानुषेषु विशेषतः अक्षयम् यौवनम् प्राप्ता अमर्यश्च भविष्यथ। तस्य तद्वचनम् श्रुत्वा वायोरक्लिष्टकर्मणः अपहास्य ततो वाक्यम् कन्याशतमथाब्रवीत्। अन्तश्चरसि भूतानाम् सर्वेषाम् सुरसत्तम प्रभावज्ञाश्च ते सर्वाः किमर्थमवमन्यसे। कुशनाभसुता देव समस्ताः सुरसत्तम स्थानाच्चावयितुम् देवम् रक्षामस्तु तपो वयम्। मा भूत्सकालो दुर्मेघः पितरम् सत्यवादिनम् अवमन्यस्वधर्मेण स्वयम् वरमुपास्महे। पिता हि
प्रभुरस्माकं दैवतं परमं च सः यस्य नो दास्यति पिता स नो भर्ता भविष्यति। तासां तु वचनं श्रुत्वा हरिः परमकोपनः प्रविश्य सर्वगात्राणि बभञ्ज भगवान् प्रभुः। अरत्निमात्राकृतयो भग्नगात्राभयार्दिताः ताः कन्या वायुना भग्ना बिभिषुर्नृपतेर्गृहम् प्रविश्य च सुसम्भ्रान्ताः सलज्जाः साश्रलोचनाः। स च तादयिता भग्नाः कन्याः परमशोभनाः दृष्ट्वा दीनांस्तदा राजा सम्भ्रान्त इदमब्रवीत्। किमिदं कथ्यतां पुत्र्यः को धर्ममभवन्यते कुब्जाः केन कृता सर्वा चेष्टयन्त्यो। नाभिभाषत किमिदं कथ्यतां पुत्र्यः को धर्ममभमन्यते कुब्जाः केन कृता सर्वाश्चेष्टन्त्यो। नाभिभाषत किमिदं कथ्यतां पुत्र्यः को धर्ममभमन्यते कुब्जाः केन कृता सर्वाश्चेष्टन्त्यो। नाभिभाषत किमिदं कथ्यतां पुत्र्यः को धर्ममभमन्यते कुब्जाः केन कृताः सर्वाश्चेष्टन्त्यो। नाभिभाषत एवं राजा विनिष्यस्य समाधिं सन्दधे ततः एवं राजा विनिष्वस्य समाधिं सन्दधे ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वात्रिंशः सर्गः।